तद्धितार्थोत्तर पद समाहारे च, किम सूत्रम तद्धितार्थोत्तर पद समाहारे च, एतद् बहु व्यापकं सूत्रमस्ति अत्र। तद्धितार्थोत्तर पद समाहारे सप्तम एकवचनान्तं च अव्ययपदं द्विपदमिदं सूत्रं तद्धितार्थोत्तर पद समाहारे च इति सूत्रं। तद्धितस्य अर्थः तद्धितार्थः, तद्धितार्थश्च उत्तरपदञ्च समाहारश्च इति तद्धितार्थोत्तरपदसमाहारम्। तस्मिन् तद्धितार्थोत्तरपदसमाहारे तद्धितार्थश्च उत्तरपदञ्च समाहारश्च इति तद्धितार्थोत्तरपदसमाहारम् तस्मिन् तद्धितार्थोत्तरपदसमाहारे। का समासः? समाहारद्वन्द्वः। विद्यम् तर्हि अत्र सप्तमी अस्ति, तर्हि पृथक् पृथक् पदानि यदि स्वीकुर्मः तर्हि तद्धितार्थे उत्तरपदे समाहारे इति भवति। तर्हि अत्र या सप्तमी अस्ति तत्र विषयभेदेन अत्र पृथक् पृथक् सप्तमी अस्ति। तद्धितार्थे नाम तद्धितार्थविषये, तद्धितार्थे नाम तद्धितार्थविषये, उत्तरपदे नाम उत्तरपदे परे, परसप्तमी, वैशेषिकसप्तमी पूर्वम् अनन्तरं परसप्तमी, समाहारे वाच्ये, समाहारे वाच्ये, तर्हि पृथक् पृथक् अस्ति। बुद्धं वा? अर्थविषयचिन्तनं करिष्यामः अनन्तरम्। इदानीम् अनुवृत्तिः। पूर्वकालैकसर्वजरत्पुराणनव केवलाः समानाधिकरणेन इत्यस्मात् समानाधिकरणेन, दिक्संख्ये संज्ञायाम् इत्यस्मात् दिक्संख्ये, समासः तत्पुरुषः विभाषा सहसुपा सुप् इत्यादीनां सम्बन्धः अस्ति। स्पष्टम्? तर्हि इदानीम् अर्थः भविष्यति तद्धितार्थे। बुद्धम्? तद्धितार्थविषये, उत्तरपदे परे, समाहारे च वाच्ये। बुद्धम्? दिग्वाचकं संख्यावाचकञ्च समर्थं सुबन्तं समानाधिकरणेन समर्थेन सुबन्तेन सह विकल्पेन समस्यते सः तत्पुरुषसंज्ञकः भवति। स्पष्टं वा? तर्हि किं किं? तद्धितार्थे विषये, उत्तरपदे परे, समाहारे च वाच्ये, दिग्वाचकं संख्यावाचकञ्च समर्थं सुबन्तं समानाधिकरणेन समर्थेन सुबन्तेन सह विकल्पेन समस्यते सः तत्पुरुषसंज्ञकः भवति। का अर्थः पुनः? तद्धितार्थे विषये, उत्तरपदे परे, समाहारे च वाच्ये, दिग्वाचकं संख्यावाचकञ्च समर्थं सुबन्तं समानाधिकरणेन समर्थेन सुबन्तेन सह विकल्पेन समस्यते सः तत्पुरुषसंज्ञकः भवति। स्पष्टम्? यथा यथा उदाहरणं दत्तं, पूर्वस्यां शालायां भवः। किं? पूर्वस्यां शालायां भवः। अत्र एवमस्ति, अग्रे सूत्रम् आयास्यति, दिक् पूर्वपदात् संज्ञायां यः, दिक्पूर्वपदात् संज्ञायां यः इति सूत्रमस्ति खलु अत्र, दिक्पूर्वपदात् असंज्ञायां यः, तर्हि दिक्पूर्वपदात् असंज्ञायां यः इति सूत्रम् अग्रे आयास्यति, तेन सूत्रेण य प्रत्ययस्य विधानं क्रियते। कस्य प्रत्ययस्य? य प्रत्ययस्य। तद्धितप्रत्ययः अस्ति, अग्रे सः प्रत्ययः अस्माभिः विधातव्यः अस्ति। अतः अत्र तद्धितार्थविषयः अस्ति, तद्धितस्य अर्थः तद्धितार्थः, तस्य विषयः अस्ति।
पूर्वस्याम शालायाम भवः भवः इति कथनेन भवः इति अर्थः अस्ति तद्धितस्य अर्थः यदा वयं तद्धितं पठामः तदा वयं ज्ञास्यामः भवः इति तद्धितस्य अर्थः अस्ति भवः इति किमस्ति तद्धितस्य अर्थः तर्हि पूर्वस्याम शालायाम भवः इति कथनेन भवः इति कथनेन तद्धितस्य अर्थः अत्र विषयरूपेण अस्ति इति बोधयितुम् इच्छामः नाम अत्र तद्धितार्थविषयः अस्ति कः विषयः अस्ति तद्धितार्थविषयः बुद्धं वा पूर्वस्यां शालायां भवः तर्हि भवः इति कथनेन अत्र तद्धितार्थविषयः अस्ति इति बुध्यते बुद्धं वा तर्हि अस्यां स्थित्यां पूर्वाङ्गि शालाङ्गि अलौकिकः विग्रहः लौकिकः कथं भविष्यति पूर्वस्यां शालायां भवः इति कृत्वा वयं तद्धितार्थविषयमपि दर्शयामः तर्हि लौकिकः विग्रहः अभूत् पूर्वस्यां शालायां भवः तर्हि भवः इति अर्थदर्शनमात्रमस्ति अलौकिकः विग्रहः कथं पूर्वाङ्गि शालाङ्गि इति स्थितिः तर्हि अत्र तद्धितार्थविषयः अस्ति न वा विषयत्रयमस्ति तद्धितार्थविषये उत्तरपदे परे समाहारे च वाच्ये इति त्रयाणामपि वयम् उदाहरणानि वदिष्यामः इदानीं वयं वदन्तः स्म तद्धितार्थे विषये तर्हि अत्र तद्धितार्थविषयः अस्ति इति अस्माभिः विग्रहेण ज्ञातं बुद्धं वा अतः तर्हि अलौकिकः विग्रहः अभूत् पूर्वाङ्गि शालाङ्गि बुद्धं समासः प्रातिपदिकसंज्ञा उपसर्जनसंज्ञा पूर्वप्रयोगः विभक्तिलोपादिकम् अभूत् सर्वम् अभूत् तर्हि पूर्वा शाला इति स्थितिः अभूत् अस्यां स्थित्यां वार्तिकमागतं सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः गतसत्रे अपि अस्य विषये अस्माभिः किञ्चित् चर्चा कृता आसीत् सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः वृत्तिमात्रे सर्वनाम्नः पुंवद्भावः भवति कृत्तद्धितसमासैकशेषसनाद्यन्तधातुरूपाः पञ्चवृत्तयः सन्ति तत्र यत्र कुत्रापि सर्वनामसंज्ञकः शब्दः भवति तर्हि तत्र यदि स्त्रीलिङ्गम् अस्ति तर्हि पुल्लिङ्गं भवति तर्हि सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः भविष्यति स्पष्टं वा तर्हि किं भविष्यति पूर्व तर्हि पूर्वशाला इति स्थितिः का स्थितिः अभूत् तर्हि अत्र तद्धितार्थस्य विषयः आसीत् नाम तद्धितप्रत्ययः करणीयः इति स्थितिः आसीत् अतः इदानीं तद्धितप्रत्ययः विधीयते बुद्धं वा तर्हि तद्धितप्रत्ययस्य विधानस्य यदा विवक्षा भवति तदा एव प्रथमं समासः ततः परं तद्धितप्रत्ययः स्पष्टं वा तर्हि इदानीं तद्धितप्रत्ययः आयास्यति तर्हि पूर्वशाला इति शब्दः अस्ति ञ प्रत्ययविधायकं विधिसूत्रमागतं दिक्पूर्वपदात् असंज्ञायां यः इति सूत्रं किं सूत्रं दिक्पूर्वपदात् असंज्ञायां यः तर्हि दिक्पूर्वपदात् पञ्चम्येकवचनान्तम् असंज्ञायां सप्तम्येकवचनान्तं यः प्रथमैकवचनान्तं त्रिपदमिदं सूत्रं दिक्पूर्वपदात् असंज्ञायां यः इति सूत्रं दिक् पूर्वपदं यस्य तत् दिक्पूर्वपदं तस्मात् दिक्पूर्वपदात् वृद्धं न संज्ञा असंज्ञा तस्याम् असंज्ञायां स्पष्टं वा तर्हि अत्र प्रत्ययः परश्च प्रातिपदिकात् शेषे बुद्धं तद्धिताः एतेषाम् अधिकाराः बुद्धं वा तर्हि किं किम् आगतम् शेषे तद्धिताः प्रत्ययः परश्च प्रातिपदिकात् इति तर्हि अर्थः भविष्यति दिक्पूर्वपदात् बुद्धं वा प्रातिपदिकात् दिक्पूर्वपदात् प्रातिपदिकात् गतं वा
असंज्ञायाम शेषे अर्थे तद्धित संज्ञक य प्रत्यय भवति। बुद्धं वा? दिक् पूर्वपदात् प्रातिपदिकात्। अत्र यद्यपि प्रातिपदिकम् इति उक्तं परन्तु प्रातिपदिक प्रकृतिकात् सुबन्तात् इत्यर्थः भवति, तेन वयं सुबन्तात् इति वदिष्यामः। तर्हि दिक् पूर्वपदात् सुबन्तात्, यतः सुबन्तात् तद्धितोत्पत्तिः, तद्धितोत्पत्तिः कस्मात्? सुबन्तात्। कदाचित् वयं वदिष्यामः प्रातिपदिकात् अपि तद्धितोत्पत्तिः भवति, परन्तु बहु अल्पस्थाने अस्ति तत्। अतः व्यापकरूपेण चिन्तयामश्चेत् सुबन्तात् तद्धितोत्पत्तिः इति अस्ति। अतः अर्थमेवं वदिष्यामः, दिक् पूर्वपदात्, दिक् पूर्वपदात् सुबन्तात्। दिक् पूर्वपदात् नाम दिग्वाचक पूर्वपदात्। दिग्वाचकं पूर्वपदं यस्य तस्मात् सुबन्तात्। दिग्वाचकं सुबन्तं दिग्वाचकं पूर्वपदं यस्य तस्मात् सुबन्तात्। ज्ञातं वा? दिग्वाचकं पूर्वपदं यस्य तस्मात् सुबन्तात् तद्धित संज्ञक शेषे अर्थे तद्धित संज्ञक य प्रत्यय भवति असंज्ञायां। वदामः दिग्वाचक पूर्व दिग्वाचकं पूर्वपदं यस्य तस्मात् सुबन्तात् परः, तस्मात् सुबन्तात् परः शेषे अर्थे तद्धित संज्ञक य प्रत्ययः भवति असंज्ञायां। पुनः वदिष्यामः, दिग्वाचकं पूर्वपदं यस्य तस्मात् सुबन्तात् परः शेषे अर्थे तद्धित संज्ञकः य प्रत्ययः भवति असंज्ञायां। बुद्धं वा? तर्हि अत्र असंज्ञा अस्ति, पूर्वस्यां शालायां भवः, तर्हि शाला नाम पाठशाला पाकशाला किमपि शाला अस्ति, तर्हि पूर्वस्यां शालायां यः भवति सः इति अस्ति, अत्र संज्ञा नास्ति। स्पष्टं? तदा पूर्वशाला इति दिग्वाचकं पूर्वपदं यस्य तादृशं सुबन्तम् अस्ति न वा? अत्र पूर्वशाला अस्ति खलु, अत्र अस्य पूर्वम् अस्माभिः समासः विहितः, समासानन्तरं प्रातिपदिकसंज्ञादिकं सर्वं कृत्वा पूर्वशाला अवशिष्टा, ततः परं तत्र पुनः सुबन्तोत्पत्तिः प्रातिपदिकत्वात् पुनः सुबादयः। तत्र पूर्वस्यां शालायां भवः इति अर्थः आनेतव्यः इति कारणेन तत्र सप्तमी आयाति साक्षात्। का विभक्ति? सप्तमी। अतः ङि पूर्वशाला ङि इति स्थितिः भवति। तर्हि तस्मात् सुबन्तात् य प्रत्ययस्य विधानं कर्तव्यमस्ति। ङि प्रत्ययः किमर्थम् आनेतव्यः इति बुद्धं वा? यतः अत्र पूर्वस्यां शालायाम् इति यः अर्थः अस्ति, अधिकरणरूपः यः अर्थः, सः अर्थः बोधनीयः। तर्हि का विभक्तिः आयास्यते? सप्तमी। अतः एव अस्माभिः सु औजास् इति न, साक्षात् ङि प्रत्ययः आनीतः। स्पष्टं वा? तर्हि पूर्वशाला ङि इति स्थितिः अस्ति। का स्थितिः अस्ति? पूर्वशाला ङि। तदा अस्मात् सुबन्तात्। इदानीम् अर्थस्य चिन्तनं कुर्मः। दिग्वाचकं पूर्वपदं यस्य सुबन्तस्य, तादृशं सुबन्तं किम्? पूर्वशाला ङि इति सुबन्तम्। तस्मात् सुबन्तात् तद्धितसंज्ञकः कः प्रत्ययः? य प्रत्ययः भवति असंज्ञायां। तर्हि य प्रत्ययः विधीयतम्। बुद्धं वा? तर्हि पूर्वशाला ङि इत्यस्मात् सुबन्तात् य प्रत्ययः, य प्रत्ययः अभूत्, तेन पूर्वशाला य इति स्थितिः। तत्र प्रथमः वर्णः अस्ति य, तस्य चुटु इत्यनेन इति संज्ञा, तस्य लोपः इत्यनेन लोपः। किम् अवशिष्टम्?
तरे पूर्वशाला अ इति स्थिति है, का स्थिति अभूत पूर्वशाला अ। तत्र वृद्धि विधायकं विधि सूत्रम आयाति तद्धिते स्वचामादेहे इति सूत्रम। किम सूत्रम? तद्धिते स्वचामादेहे इति सूत्रम। एतत् सूत्रमपि स्पष्टं ज्ञातव्यं यतः तद्धिते अस्य सूत्रस्य बहु कार्यमस्ति। वृद्धि विधायकं विधि सूत्रम् तद्धितेषु सप्तमी बहुवचनान्तम् अचाम षष्ठी बहुवचनान्तम् आदेहे षष्ठ्येकवचनान्तम्। त्रिपदमिदं सूत्रम् तद्धितेषु अचाम आदेहे इति सूत्रम्। अचोणिति इति आयाति मृजेर्वृद्धि इत्यस्मात् वृद्धिः आयाति। बुद्धम् अङ्गस्य अधिकारः अस्ति, स्पष्टं वा? अचोणिति मृजेर्वृद्धि इत्यस्मात् वृद्धिः, अङ्गस्य अधिकारः, इदानीम् अर्थः भविष्यति। तद्धितेषु अचाम् आदेः अचः ततः आयाति, आदेः अचः वृद्धिः ञेति णेति च तद्धिते। तद्धितेषु अस्ति खलु, तस्य सम्बन्धः ञेति इत्यनेन सह करणीयः, तर्हि एवं भविष्यति ञेति णेति च तद्धिते परे। कस्मिन् परे? ञेति णेति च तद्धिते परे। बुद्धम्? यद् अङ्गम् इति णिति च तदिते परे यत् अङ्गम्, तस्य अङ्गस्य अचाम् नाम अत्र निर्धारणे षष्ठी अस्ति, नाम अचसु अचाम् मध्ये यः प्रथमः अच् तस्य स्थाने वृद्धिः भवति। बुद्धम्? एवं भविष्यति इति णिति च तद्धिते परे यद् अङ्गम्, तस्य अङ्गस्य अचां मध्ये यः प्रथमः च तस्य स्थाने वृद्धिर्भवति। कः अर्थः भविष्यति? इति णिति च तद्धिते परे यत् अङ्गम्, तस्य अङ्गस्य अचां मध्ये यः प्रथमः च तस्य स्थाने वृद्धिर्भवति। बुद्धम्? इति णिति च तद्धिते परे यत् अङ्गम्, तस्य अङ्गस्य अचां मध्ये यः प्रथमः च तस्य स्थाने वृद्धिर्भवति। बुद्धं वा? यथा इदानीम् उदाहरणेन इतोपि स्पष्टं भविष्यति, पूर्वशाला नि य का स्थितिः अस्ति? पूर्वशाला नि य य इत्यत्र अ अस्ति, तर्हि प्रथमं यदा पूर्वशाला ङि अ इति स्थितिः अस्ति खलु, तस्मिन् काले तद्धितत्वात् अस्यापि प्रातिपदिकसंज्ञा कर्तव्या। बुद्धं वा? कृत्तद्धितसमासाश्च प्रातिपदिकत्वात् पुनः अत्रापि सुपो लुक् सुपः लुक्। बुद्धं वा? पुनः पूर्वशाला अ इति स्थितिः, का स्थितिः? पूर्वशाला अ। ज्ञातं वा? प्रथमं तद्धितो तद्धितत्वा तत्र प्रातिपदिकसंज्ञा विभक्तिलोपः, पूर्वशाला अ इति स्थितिः। इदानीम् अत्र य प्रत्ययः कीदृशः? ञेत् प्रत्ययः। तस्मिन् परे अङ्गं किं? पूर्वशाला। तत्र के के अचवर्णाः? पकारोत्तरवर्ती ऊकारः, वकारोत्तरवर्ती अकारः, षकारोत्तरवर्ती आकारः, लकारोत्तरवर्ती आकारः, एवं चत्वारः सन्ति। तेषु प्रथमः अच् कः? ऊ। पकारोत्तरवर्ती ऊकारः, तस्य स्थाने वृद्धिः। तर्हि ऊ स्थाने वृद्धिः, वृद्धिः नाम आ ऐ औ। तर्हि अत्र किं भविष्यति ऊ स्थाने? औ। तर्हि पौर्वशाला इति स्थितिः, पौर्वशाला अ, पौर्वशाला अ। बुद्धं? तस्मिन् प्रत्यये परे पूर्वस्य भसंज्ञा अस्ति, पूर्वस्य का संज्ञा अस्ति? भसंज्ञा। अतः यस्येति च इत्यनेन आकारस्य लोपः भवति, पौर्वशाल अ वर्णसम्मेलने पौर्वशाल, पुनः स्वाद्युत्पत्तिः स्वादिकार्यं कुर्मश्चेत्
पौर्वशालः इति रूपं सिद्धं बुद्धं वा तर्हि अत्र तद्धितार्थे विषये कथं समासः भवति इति उदाहरणं प्रदर्शितं इतः परं समा उत्तरपदे परे समाहारे च वाच्ये कथं समासः भवति इति अग्रे चर्चनीयमस्ति अस्तु।